गोविन्द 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 वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्त्यसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम् पद्मावती पाहि अलमेल्मङ्गा पद्मनाभप्रिया अलमेल्मङ्गा पद्मोद्भवा पाहि अलमेल्मङ्गा पद्मालया पाहि अलमेल्मङ्गा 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 पाहि हरिप्रिये विराजति वाक्पतङ्गा शिश्रिये प्रत्यस्य वहद्युभिः प्राणादपानत्यन्तश्चरति रोचनाय व्याख्यान्महिषास्तु वः क्रुद्धः परोपमन्युन् यदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि मन्युपराप्तश्च पृथिवी मनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीता समुद्रपति सावित्री हनो देवी मह्यगी महोधरणी महोव्यधिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सुरसरिहा वायुमती जलशयनी श्रियं धाराया सत्यन्धोपरि मेदिनी परिधत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभा धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि धराय प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि प्रचोदयात् शृण्वन्ति श्रोणाममृतस्य गोपाम् यामस्यावुपसृणामि वाचम् महीं देवीं विष्णुपत्नीमजोर्याम् मेनागो हविषा यजामः त्रेधा विष्णुरुगायो विचक्रमे महेन्द्रिवं पृथिवीमन्तरिक्षम् तच्छ्रोणैति श्रवयिच्छमानाम् पुण्यग्रश्लोकं यजमानाय गृह्णति गृणाहि कृतवती सविधराधिपत्यै पयस्वधीरन्तिराशानोऽस्तु ध्रुवादिशां विष्णुपत्न्यघोरास्येषा नासहसो या मनोता बृहस्पतिर्मातरिष्वोदवायः सन्धुवानावाता अभिनो गृह्णन्तु विष्टम्भो दिवो धरुणः पृथिव्या
अस्येषा न जगतो विष्णुपत्नी तन्नो मित्रस्यं वरुणः सन्नो भवत्वर्यमा तन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः सन्नो मित्रः संवरुणः तन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत् आवीद्वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो वाचे याचोदिताय चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमो ऋषिभ्यो मन्त्रकृभ्यो मन्त्रपदेभ्यो मामृषयो मन्त्रकृतो मन्त्रपदयः परादुर्माहमृषीन् मन्त्रकृतो मन्त्रपदेन् परादां वैश्वदेवीं वाचमुद्यासकं शिवामदस्तां जुष्टां देवेभ्यः शर्मणेभ्यो शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानौ मृत्योर्मापातं प्राणापानौ मामाहाशिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्याम् मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरो नो मदन्तु ॐ शान्ति शान्ति शान्तिः तच्छंयोरावृणीमहे गातुं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्ति गातु भेषजम् सन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्तिः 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 मातरिश्वासन्नस्तपतु सूर्यः अहानिशं भवन्तु नः सकं रात्रिः प्रतिधीयताम् संषाणो व्यच्छतु समादित्य उदेतु नः शिवानः सन्तमा भव सुमृटीका सरस्वती व्योमसन्दृशे जैवास्त्वशिवास्तु मद्वास्तु
भवन्तो भूयास्ममावास्त्वश्चित्स्मक्यवास्तस्य भूया योऽस्मान्वेष्टियं च वयं विष्मः प्रतिष्ठावन्तो भूया स्वमय प्रतिष्ठाय चित्मह्य प्रतिष्ठस्य भूया योऽस्मान् द्वेष्टियं च वयं विष्मः आवातवाहि भेषजम् विवातवाहि यत्रपः हि विश्वभेदो देवानां दूत ईयसे द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परा न्यो वातु यद्रपः यददो वातते गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो नो मह आवह वात आवातु भेषजम् शम्भोर्मयो भूर्मयः शान्तिर्मे अस्तु शान्तिः तयाहं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः ये हस्रेश्चक्रे कद्रजश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तु मनोत्तिष्ठन्तु क्रेश्चतपो प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहादिषु उदायुषा स्वायुषा दोषधीनागं रसेनोत्पर्जन्यस्य शुष्मेणो दस्साममृतागम् अनो चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतकं शृण्वाम शरदः शतं प्रब्रवाम शरदः शतमजेत श्याम शरदः शतं चक्षुसूर्यं दृशे उदगान्महतोर्नवा विभ्राजमानः शरीरस्य मध्यां समावृषभो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोदन्यसि ब्रह्मण आनीस्तो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणामहीधारितमेनेन महदन्तरिक्षं दिवं दाधार पृथिवीगं सदेवा यदहं देव तदहं धारयामि मामद्वेदोऽधिविश्रसत् मेधामनीषे माविशदागं समीचे भूतस्य भव्यस्यावरुध्ये सर्वमायुरयानि सर्वमायुरयानि आभिर्गीर्भिर्यदतो नमो नमः प्यायय हरिवो वर्धमानः यदा स्तोत्रेभ्यो महि गोत्रारुजासि इष्टभाजो अधरे स्यामा ब्रह्म प्रावादे स्वतन्नो आसीत् ॐ शान्ति शान्ति शान्तिः शिक्षां व्याह्यास्यामः वर्णस्वरः मात्राफलं सामसन्तानः यद्यदशीक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अथा तस्संहिताया
उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिवेद्यमधिप्रजमध्यात्मा तामसंहितायत्याचक्षते अथाधिलोक पृथिवीपूर्वरूपम् द्यौरुत्तररूप आकाशसन्धिः वायुस्सन्धान इत्यधिलोकम् अथाधिज्योतिष अग्निपूर्वरूपम् आदित्य उत्तररूप आपस्सन्धिः वैद्युतसन्धान इत्यधिज्योतिषम् अथाधिविद्य आचार्यपूर्वरूपम् अन्तेवास्युत्तररूप विद्यासन्धिः प्रवचनगं सन्धान इत्यधिविद्यम् अथाधिप्रज मातापूर्वरूपम् पितोत्तररूप प्रजासन्धिः प्रजननगं सन्धान इत्यधिप्रजम् अथाध्यात्मा अधरानुपूर्वरूपम् उत्तराहणरुत्तररूप वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मा इति मामहासंहिताः एवमेतामहासंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नार्गेण सुवर्गेण लोकेन छन्दसा मृषभो विश्वरूपः छन्दोऽव्योऽध्यमृता सम्बभूव त्वमेन्द्रो मेधया आस्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षण जुह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुव ब्रह्मणः कोशोऽसि मेधया विहितः श्रुतं मे गोपाया आवहन्ति विदन्वाना पर्वाणा चिरमात्मनः वासागंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह सोमसां पशुभिः सह स्वाहा आमायन्त ब्रह्मचारिणः स्वाहा यशो जने सा निस्वाहा श्रेयान्वस्य सोमानि स्वाहा तन्त्वा भगप्रविशानि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रशाखे गाहन्वयमृगे स्वाहा यथा प्रवतायन्ति यथामासार्जर एवं मां ब्रह्मचारिणः धातरायन्तु सर्वधः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व भूर्भुवस्व भरिदिवा एतास्तिस्रो व्याहृदयः तासामुहस्मै तान् चतुर्थी महाजमस्य प्रवेदयत् मह इति तद्ब्रह्म स आत्मा अङ्गान्यन्या
अयं लोकः भुव इत्यन्तरिक्षम् सुवरित्यसौ लोकः मह इत्यादित्यम् आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वै अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिर्गंसि महीयन्ते भूरिति वार्चः भुव इति सामानि सुवरिति यजोगुंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरितिव्यानः मह इत्यन्नम् अन्येन वाव सर्वे प्राणामहीयन्ते तावा एताश्चतस्रश्चतुर्धा तदस्रश्चदस्रो व्याहृदयः आयो वेदा सवेद ब्रह्मा सर्वेऽस्मै देवा बलिमा वहन्ति तय एषोऽन्त्रहृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके एतस्तन इव बलम्पते सेन्द्रयोनिः यत्रासोके शान्तो विवर्तते शीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्म प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनोवाक्त्वके कर्ममागं सद्गस्तावास्ति मध्या एतदधिविधाय ऋषिरवोचते पान्तं वा इदगं सर्वम् पाङ्क्ते नैव पाङ्क्तज्ञस्पृणोतीति ओमिति ब्रह्मा ओमितीदगं सर्वम् ओमित्येतदनहृदि हस्मवा अप्यो श्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगं सोमिति सहस्राणि सगंसन्ति ओमित्यध्वर्यो प्रतिगरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रवक्षन्नः ब्रह्मोपा प्नवानिति ब्रह्मैवोपाप्नोति स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च नमश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च नमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय
प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मनुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवताराधीतरः तप इति तपो नित्यः पौरुषेष्टिः स्वाध्याय प्रवचने एवेति नाकमौद्गल्यः तद्धि तपस्तद्धि तपः अहं वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वमित्रो वाजिनीव स्वमृतमस्मि द्रविणगं सवर्चस सुमेधा अमृतोक्षितः इति त्रिसङ्गोर्वेदानुवचन मनुषास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमादः आचार्याय प्रियं धनमाहृत्य प्रजातन्त्रं मा व्यवसेत्सि सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यां न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि न इतराणि के चास्मच्छ्रेयागंसो ब्राह्मणाः तेषान्वयासनेन प्रश्वसितव्यम् श्रद्धया देय अश्रद्धया देयम् श्रिया देय धिया देयम् भिया देय संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् स्यात् एतत्र ब्राह्मणाः संवर्षिणः युक्ता आयुक्ताः लोक्षाधर्मकामाः स्युः यथा ते तत्र वर्तेरन् तत्र वर्तेधाः अथाभ्याख्यातेषु एतत्र ब्राह्मणाः संवर्षिणः युक्ता आयुक्ताः अलोक्षाधर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेधाः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एषदनुशासनम् एवमुपासितव्य एवमुचैतदुपास्य सन्नो मित्रः संवरुणः न भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीद आवीन्मा आवीद् वक्तारम् ॐ शान्ति
शान्तिः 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 ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशात् वायुः वायुरग्निः अग्नेरापः अभ्यपृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः तस्येदमेव शिरः अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजाः प्रजायन्ते राष्ट्राश्च पृथिवेगश्रिताः अथो अन्नेनैव जीवन्ति अदेन तपियन्तं ततः अन्नगं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वै तेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्येन वर्धन्ते अद्यतेत्ति च भूतानि तस्मादन्नं तदुच्यत इति तस्माद्वाये तस्मादन्नरसमयात् अन्योन्दर आत्मा प्राणमयः तेनैष पूर्णः समायेष पुरुषविद एव तस्य पुरुषविधता अन्वयं पुरुषविदः तस्य प्राण एव शिरः ज्ञानो दक्षिणपक्षः अपान उत्तरः पक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवा अनुप्राणन्ति मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुधमुच्यत इति तस्यैष एव शारीर आत्मा यत्पूर्वस्य तस्माद्वाये तस्मात् प्राणमयात् अन्येन्दर आत्मा मनोमयः तेनैष पूर्णः समायेष पुरुषविद एव तस्य पुरुषविधता अन्वयं पुरुषविदः तस्य यजुरेव शिरः दक्षिणपक्षः सामोत्तरः पक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शरीर आत्मा पूर्वस्यास्माद्वाये तस्मान्मनोमयात् अन्योन्दर आत्मा विज्ञानमयः तेनैष पूर्णः एष पुरुषविद
पुरुषविध एव तस्य पुरुषविधता अन्वयम् पुरुषविदः तस्य श्रद्धैव शिरः उदम् दक्षिणपक्षः सत्यमुत्तरपक्षः योग आत्मा महपुच्छं प्रतिष्ठा तदप्येतश्लोको भवति विज्ञानं यज्ञन्तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्वेदा तस्माच्चेन्न प्रमाद्यते शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यै स एव शारीर आत्मा पूर्वस्य तस्माद् विज्ञानमयात् अन्योऽन्तर आत्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः उत्तरपक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव एव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनन्ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातो न प्रश्नः उत विद्वानमन्लोकं प्रेत्य कश्चन गच्छति आहो विद्वानमन्लोकं प्रेत्य कश्चित् समेष्णुता शोकामयता बहुस्यां प्रजायेति तपोतप्यता सदपस्तत्त्वा जगं सर्वमसृजत यदिदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य तद्गच्छत्यभवत् निरुक्तं च निरुक्तं च निलयनं च निलयनं च विज्ञानं च विज्ञानं च सत्यं च मृतं च सत्यमभवत् यदिदं किञ्च सत्यमित्याचक्षते तदप्येष श्लोको भवति असद्वा इदमग्र आसीत् ततो वै सदजायत तदात्मानस्वयमकुरुत तस्मात् तत्सुकृतमुच्यत इति यद्वै तत्सुकृतम् रसो वै सः रसज्ञह्येवायल्लब्ध्वानन्दी भवति ह्येवान्यात् कप्राण्यात् आकाशानन्दो न स्यात् शक्येवानन्दयाति यदाख्येवैत एतस्मिन्न दृश्येनात्मे निरुक्ते निलयने भयं प्रतिष्ठां विन्दते अथ सो भयङ्कतो भवति यदास्यैवैष एतस्मिन्नुदरमन्तरं कुरुते अथ तस्य भयं भवति तत्त्वेव भयं विदुषो मन्वानस्य तदप्येष श्लोको भवति ईशास्माद्वातः पवते सूर्यः ईशास्मादग्निश्चेन्द्रश्च मृत्युर्धावति
पञ्चम इति ऐशानन्तस्य मे मागं सा भवति युवा स्यात् साधु युवाध्यायकः आशिष्ठो दृढिष्ठो बलिष्ठः तस्येयं पृथिवी सर्वाविद्यस्य सर्वाविद्यस्य पूर्णा स्यात् स एको मानुष आनन्दः ते सदं मानुष आनन्दः एको मनुष्य गन्धर्वाणामानन्दः श्रोत्रियस्य श्रोत्रियस्य च कामः तस्य ये सदं मनुष्य गन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्य ते ये सदं देवगन्धर्वाणामानन्दाः स एकः पितॄणां चिरलोकलोकानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये सदं पितॄणां चिरलोकलोकानामानन्दाः स एक आजानजानान् देवानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये सदमाजानजानान् देवानामानन्दाः स एकः कर्मदेवानां देवानामानन्दः ये कर्मणा देवानपि यन्ति श्रोत्रियस्य च कामः तस्य ते ये सदं कर्मदेवानां देवानामानन्दाः स एको देवानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये सदं देवानामानन्दाः स एक इन्द्रस्यानन्दः श्रोत्रियस्य च कामः तस्य ते ये सदमिन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः श्रोत्रियस्य च कामः तस्य ते ये सदं बृहस्पतेरानन्दाः स एकः प्रजापतेरानन्दः श्रोत्रियस्य च कामः तस्य ते ये सदं प्रजापतेरानन्दाः स एको ब्रह्मण आनन्दः श्रोत्रियस्य च कामः तस्य स यश्चायं पुरुषे यस्तासावादित्ये स एकः स एवं विद् अस्माल्लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्च नेति एतगं हवावन तपति किमहगं साधुना करवम् किमहं पापमकरवमिति स य एवं विद्वानेते आत्मानग्नस्कृते उभे वै स एते आत्मानग्नस्कृते य एवं वेद
इत्युपनिषदे भृगुर्वै वारुणिः वरुणं पितरमुपससार अधीः भगवो ब्रह्मेति तस्मायेतत् प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तगंहोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयञ्चभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति सदबोधप्यता सदपस्तप्त्वा अन्नं ब्रह्मेति व्यजानात् अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्तभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीः भगवो ब्रह्मेति तगंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सदपोधप्यता सदपस्तत्त्वा प्राणो ब्रह्मेति व्यजानात् प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ते प्राणं प्रयञ्चभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीः भगवो ब्रह्मेति तगंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सदपोधप्यता सदपस्तप्त्वा मनो ब्रह्मेति व्यजानात् मनसोऽत्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनःप्रयञ्चभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीः भगवो ब्रह्मेति तगंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सदपोधप्यता सदपस्तप्त्वा గంధము పూసే వేళ కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేళ కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా అద్దము చూచే వేళే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా అద్దము చూచే వేళే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా దగ్గరి కన్నుల కంటే కమలము ఘనమా గద్దరి కన్నుల కంటే కమలము ఘనమా గంధము పూసే వేళ కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా బంగారు
పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చిన బంగారు వెట్టే వేలే పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చిన ఉంగరాలేటికి నీ ఒడి కప్పు వేళ ఉంగరాలేటికి నీ ఒడి కప్పు వేళ పెంగళి మణులోని వేలిగోర బోలున పెంగళి మణులోని వేలిగోర బోలున గంధము పూసే వేలే కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా సవరమేటికి నే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చిన సవరమేటికి నే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చిన ఇవల జవులు నీకు నేలే వెంకటపతి సవరని తెమ్మోవి సవి కంటేనా ఇవల జవులు నీకు నేలే వెంకటపతి సవరని కెమ్మోవి సవి కంటేనా గంధము పూసే వేలే కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేలే కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।